तस्मात् सर्वेषु कालेषु मामनुत्तरजुद्ध च मय्यर्पिता मनो बुद्धि मामेव वैश्यसि असंशया अभ्यासयुगयुक्तेन चेतसानन्नगामिना परोमं पुरुषं दिव्यं याति पार्थानुचिन्तया कविं पुराणमनुकथितारम् अनोरवन्यांशवनुत्तरेदजो सर्वैश्च दातारमचिन्तरूपम् अदित्यवर्णं तमसो परस्तात् प्रयाणकाले मनुष्योऽचलेन भक्ता दुःखयुगबलेन चैव भ्रूममध्ये प्राणमवश्य श्रोतं परं पुरुषमुपैति दिव्याम् यदक्षरं वेदविदवदन्ति विशन्ति यत् जतय वितरागा यत् इच्छन्त ब्रह्मचर्यं चरन्ति तत्ते बोधं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोरिधि निरुद्ध च मूढाधाय आत्मनो प्राणम् अस्तितो जुगधारणा ओमीति एकाक्षरं ब्रह्म व्याहरन् मामनुस्सरान् जो प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेता सततं जो मां स्मरति नित्यशः तस्योऽहं सुलभपार्थो नित्ययुक्तस्य योगिना मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानो संसिद्धिं परमां गताः आब्रह्म भुवनात् लोका पुनरावर्ति नवर्जुना मामुपेत्य तु कौन्तेय पुनर्जन्मो न विद्यते सहस्रयुगपर्यन्तम् अहो यत् ब्रह्मणो विदु रात्रिं युगसहस्रान्ता ते अहोरात्र विदजना अव्यक्तात् व्यक्तयो सर्वे प्रभवन्ति अहो आगमे रात्र्यागमे प्रलीयन्ते तत्र एव अव्यक्तसङ्गके भूतग्रामस्वेवोऽहं भूत्वा भूत्वा प्रलीयते रात्र्यागमे अवसो पार्थो प्रभवति अहो आगमे परो तस्मात् भावोऽन्नः सनातनो जोष सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तो अक्षर इति उक्तो तमाहु परमां गतिं जं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषो स परो पार्थो भक्ता अनन्यया यस्यन्तस्तानि भूतानि जनो सर्वमिदं तथा यत्र काले तनावृत्तिमवृत्तिं चैव योगिनः प्रयातयन्ति तत्कालं भक्षामि भरतर्षभ अग्निज्योति अहो शुक्लो षण्मासा उत्तरायणम् प्रयातायन्ति तत्कालं ब्रह्म ब्रह्मविदो जना धूमरात्रि तथा कृष्ण षण्मासा दक्षिणायनम् तत्र चन्द्रमसं ज्योति योगी प्रज्ञो निवर्तते शुक्लो कृष्णे गतिः एते
जगतो शाश्वते मते एकयाति अनावृत्ति अन्यया वर्तते पुनः नयेति श्रीति पार्थो जान जुगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु युगयुक्तो भव अर्जुन वेदेषु यज्ञेषु तपो